श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच। गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम्। न न्यासो न च संस्कारो न होमो न च तर्पणम्। न मार्जनं च 50,सहस्रजपमात्रतः। सिद्ध्यत्यर्चनतः 5 सद्ब्राह्मणभोजनात्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिव ऋषिः। अनुष्टुप् छन्दः। श्रीमहागणपतिर्देवता। श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम्। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं। सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं। सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः। त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत्। अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरम्। समस्तवेदवादसत्कलाकलापमन्दिरम्। महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकम्। सरत्नहेमघण्टिकानिनादनूपुरस्वनै। मृदङ्गतालनादभेदसाधनानुरूपतः। धिमिद्धिमित्तथोङ्गथोङ्गथय्यथय्य शब्दतो। विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकम्। कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं। स्वपादपद्मसेविनामपारवैभवप्रदम्। भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं। सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं। कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः। जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः। भवार्णवस्थघोरदुर्गः चिदेकविग्रहः। यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम्। शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान्। तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं। सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं। सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः। त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत्। अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्यथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गहाचिदेकविग्रहः भवार्णवस्थघोरदुर्गहाचिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्यथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गहाचिदेकविग्रहः भवार्णवस्थघोरदुर्गहाचिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान्। तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्त्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदम्। भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः। यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान्। तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्त्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै। मृदङ्गतालनादभेदसाधनानुरूपतः धिमे धिमे तथोङ्ग थोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्त्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमे धिमे तथोङ्ग थोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा। स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरम्। महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदम्। भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं। कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः। यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीश सूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरम्। महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं। कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्यथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं। सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्यथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीशसूनुरीश्वर स्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम्। गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमि तथोङ्गथोङ्गथय्यथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। श्रीरुद्रयामलोक्तो गणेशस्तवराजः सम्पूर्णम्।